ईपीजी पाठशालायां भवतां भवतीनां च स्वागतमस्ति। मम नाम रामराज उपाध्यायः। अहं श्रीलाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठस्य पौरोहित्य विभागे उपाचार्योऽस्मि। इदानीं सामवेदः इति विषयम् अधिकृत्य भवतां पुरतः समुपस्थितोऽस्मि। अस्मिन् पाठे सामवेदस्य परिचयः भविष्यति। अस्य पाठस्य प्रस्तावना अनेन प्रकारेण ज्ञायते। यजुर्वेदभाष्ये प्राप्यते तत्रादौ ब्रह्मपरम्परया प्राप्तं वेदं मन्दमतीन् मनुष्यान् विचिन्त्य तत्कृपया चतुर्धा व्यस्य ऋक्यजुः साम अथर्वाख्यान् चतुरो वेदान् पैलवैशम्पायन जैमिनी सुमन्तुभ्यः क्रमाद् उपदिदेश। अनेन एवं स्पष्टमस्ति ऋग्वेदः, यजुर्वेदः, सामवेदः, अथर्ववेदश्च एते चत्वारो वेदाः सन्ति। एतेषां वेदानां क्रमशः आचार्याः निर्धारिताः सन्ति। यथा ऋग्वेदस्य पैलमहोदयः, यजुर्वेदस्य वैशम्पायनमहोदयः, सामवेदस्य जैमिनीमहोदयः, अथर्ववेदस्य सुमन्तुमहोदयः च। अत्र सामवेदः चतुर्षु वेदेषु तृतीयं स्थानं स्वीकरोति। तर्हि अत्र सामवेदे ये विषयाः प्रतिपादिताः सन्ति तेषां सर्वेषां विषयाणां प्रतिपादनं भविष्यति। आदौ अस्मिन् पाठे अस्मिन् विषये के शीर्षकाः भविष्यन्ति तेषां श्रवणं कुर्वन्तु। तदनन्तरं तेषाम् अनुसारेण एव सर्वेषां विवरणम् अत्र भविष्यति। प्रस्तावना अनन्तरं सामवेदस्य परिचयः भविष्यति। सामवेदस्य माहात्म्यं, सामभाष्यकाराः, सायणाचार्यः, माधवः, भरतस्वामी, गुणविष्णुः, सामवेदस्य शाखा, कौथुम शाखा, राणायणीय शाखा, जैमिनीय शाखा, सामगानस्य पद्धतिः, सामवेदे वर्ण्यविषयाः, सामगानप्रकारः, स्तोमस्तथा विस्तुतिः, सामविभागः। एते सर्वे विषयाः अत्र प्रतिपादिताः भविष्यन्ति। तर्हि सामवेदस्य परिचयः। साम्नः वेदः सामवेदः। सामवेदे पदद्वयं प्राप्यते। साम्नः वेदश्च। गीतियुक्तः मन्त्रः साम अस्ति। ऋग्वेदस्य ये मन्त्राः विशिष्टगानपद्धत्या गीयन्ते ते सर्वे साममन्त्राः सन्ति। गीतेषु सामाख्या इति निर्देशः पूर्वमीमांसायां प्राप्यते। ऋग्वेदे
स्तोत्रात्मकाः मन्त्राः, गीत्यात्मकाः मन्त्राः आङ्गुस्य साम इति अत्र एवं प्रतीयते। साममन्त्राणाम् उच्चारणे काले अङ्गुलीनाम् उपरि सामस्वराणां प्रयोगाः दृश्यन्ते। सामान्यतया एतदर्थम् अस्य नाम आङ्गुस्य साम इति ख्यातः। अत्र सामशब्दस्यापि भागद्वयं प्राप्यते। सा च अमश्चेति ततः साम्नः सामत्वम्। अत्र सा शब्दस्यार्थः सा ऋचा, अमः नाम स्वरः, अर्थात् यस्या ऋचः उपरि स्वरारोहणं कर्तुं शक्यते तस्या ऋचः नाम साम अस्ति। ऋच्यधूढं साम गीयते इति प्रसिद्धम् अस्ति। वेदानां सामवेदोऽहम् इति श्रीमद्भगवद्गीतायाम् उक्तमस्ति। ऋग्यजुसामथर्ववेदेषु सामवेदः तृतीयः वेदोऽस्ति। अस्य प्रयोगः यागादीनाम् अवसरे यज्ञमण्डपस्य पश्चिमदिशायां प्रायशो भवति। सामवेदः भागद्वयात्मको अस्ति, आर्चिकं गानञ्च। आर्चिक शब्दस्यार्थः ऋचां समूहो विद्यते। आसां ऋक्समूहानाम् अपि भागद्वयं प्राप्यते, पूर्वार्चिकम् उत्तरार्चिकञ्च। पूर्वार्चिके षट् प्रपाठकाः सन्ति। प्रत्येक प्रपाठकेषु खण्डद्वयं प्राप्यते। प्रत्येकेषु खण्डेषु दशत्याः सन्ति। प्रत्येकासु दशतिषु ऋचः विद्यन्ते। येषु प्रथमपञ्चप्रपाठकानां ऋचः ग्रामगानेति नाम्नः ख्यातोऽस्ति। षष्ठप्रपाठकस्य ऋचः आरण्यगानेति नाम्नः ज्ञायते। प्रपाठकेष्वेषु 50 संख्यकाः मन्त्राः सन्ति। उत्तरार्चिके 9 प्रपाठकाः भवन्ति। प्रथमपञ्चप्रपाठकेषु 2 भागौ स्तः। अन्तिमेषु 4 प्रपाठकेषु 3 अर्धकाः सन्ति। उत्तरार्चिकस्य समग्रमन्त्रसङ्ख्या 25,1200 सन्ति। आर्चिकद्वयेषु सम्मिलितानां मन्त्राणां संख्या 75,1800 सन्ति। तृतीयः प्रकल्पः अस्ति सामवेदस्य महत्त्वम्। यो जागारः तमु सामानि आयान्ति इत्यनेन यः जनः जागरणशीलो अस्ति तस्य पार्श्वे एव साम्नः ज्ञानं भवति। साममन्त्राणां प्रयोगेण देवानां प्रीतिर्भवति। अस्य कारणम् अस्ति गानम्। सामवेदीयमन्त्राणां गानैः सर्वाणि साध्यन्ते। सामवेदीयब्राह्मणे प्राप्यते स वा इदं विश्वं भूतम् असृजत्, तस्य सामोपजीवनं प्रायच्छत्। अर्थात् अत्र साम उपजीवनम् अस्ति। सम्यक् जीवनाय साम्नः ज्ञानं भवेद् इति तात्पर्यमस्ति। सामस्वराणां
प्रदर्शनावसरे सर्वेषां स्वराणां ग्रामाणां च विवरणं प्राप्यन्ते। सामस्वरबोधकतालिकानुसारेण सामवेदे सप्तस्वराः निगदिताः सन्ति। नारदीयशिक्षायाम् अपि प्राप्यते। सप्तस्वराः त्रयोग्रामाः मूर्छनास्त्वेकविंशतिः ताना एकोनपञ्चाशत् इत्येतत् स्वरमण्डलम्। अत्र सप्तस्वराणां विषये प्राप्यते। षट्जश्च ऋषभश्चैव गान्धारो मध्यमस्तथा पञ्चमो धैवतश्चैव निषादः सप्तमः स्वराः। गानस्य उद्भावको अस्ति अयं वेदः। गाने के स्वराः प्रयुज्यन्ते तेषां समेषां विषये ज्ञानम् अनेन सामवेदेन एव प्राप्यते। यथा प्रथमः स्वरो विद्यते षट्जः। स्वरस्यास्य स्वरबोधकवर्णः सा इति अस्ति। स्वरेणानेन देवानां तृप्तिर्भवति। मयूराद् आगतो अयं स्वरः। स्वरोत्पत्तिस्थानं कंठो विद्यते। स्वरस्यास्य प्रथमं गानम् अग्निना अभवत्। अस्य स्वरस्य देवता ब्रह्मा विद्यते। स्वरस्य अस्य उच्चारणस्थानानि नासिका कंठ तालु हृदय जिह्वा दन्तानि च सन्ति। अस्य स्वरस्य उच्चारणस्य प्रत्यक्ष संबंधः प्रकृत्या सह विद्यते। प्रकृतौ वनस्पतयः पशुपक्ष्यादयः च सन्ति। अस्य स्वरस्य संबंधः मयूरेण सह दृश्यते इत्यनेन अत्र वक्तुं शक्यते षट्जस्वरस्य संबंधः सर्वैः सह प्राप्यन्ते। सामवेदस्य द्वितीयः स्वरो विद्यते ऋषभः स्वरः। स्वरस्यास्य स्वरबोधकवर्णः रे इत्यस्ति। स्वरेणानेन ऋषीणां तृप्तिर्भवति। शुकपक्षी इव अस्य स्वरस्य वर्णम् अस्ति। गोः आगतोऽयं स्वरः। स्वरोत्पत्तिस्थानं शिरो विद्यते। स्वरस्यास्य प्रथमं गानं ब्रह्मणाभवत्। अस्य स्वरस्य देवता अग्निः ज्ञायते। स्वरस्यास्य उच्चारणस्थानानि नाभिकण्ठादयः सन्ति। सामवेदस्य तृतीयः स्वरो विद्यते गान्धारः। स्वरस्यास्य स्वरबोधकवर्णः ग इति अस्ति। स्वरेणानेन पितॄणां तृप्तिर्भवति। सुवर्णस्य इव अस्य स्वरस्य वर्णम् अस्ति। अजात् आविकात् च आगतो यं स्वरः। स्वरोत्पत्तिस्थानम् अनुनासिकं विद्यते। स्वरस्यास्य प्रथमं गानं सोमद्वारा अभवत्। अस्य स्वरस्य देवता गौ विद्यते। चतुर्थः स्वरो अस्ति मध्यमः। स्वरस्यास्य स्वरबोधकवर्णः म इत्यस्ति। स्वरेणानेन गन्धर्वाणां तृप्तिर्भवति। कुन्दपुष्पम् इव अस्य स्वरस्य वर्णम् अस्ति। क्रौञ्चाद् आगतो यं स्वरः।
प्रथमं गानं विष्णुना अभवत्। अस्य स्वरस्य देवता ब्रह्मा अस्ति। पंचमः स्वरो विद्यते पंचमः। स्वरस्यास्य स्वरबोधकवर्णः प इत्यस्ति। स्वरेणानेन देवपितृऋषीणां च तृप्तिर्भवति। कृष्णवर्णस्य इव अस्य स्वरस्य वर्णम् अस्ति। कोकिलात् आगतोऽयं स्वरः। स्वरोत्पत्तिस्थानं हृदयं विद्यते। स्वरस्यास्य प्रथमोच्चारणं नारदेनाभवत्। अस्य स्वरस्य देवता सोमो ज्ञायते। षष्ठः स्वरो विद्यते धैवतः। स्वरस्यास्य स्वरबोधकवर्णः ध इत्यस्ति। स्वरेणानेन यक्षाणां तृप्तिर्भवति। पीतवर्ण इव अस्य स्वरस्य वर्णम् अस्ति। अस्माद् आगतोऽयं स्वरः। स्वरोत्पत्तिस्थानं मस्तकं विद्यते। स्वरस्यास्य प्रथमं तुम्बूरु ऋषिणा गानम् अभवत्। अस्य स्वरस्य देवता आदित्यो विद्यते। सप्तमः स्वरो अस्ति निषादः। स्वरस्यास्य स्वरबोधकवर्णः नि इत्यस्ति। स्वरेणानेन भूतसमुदायानां तृप्तिर्भवति। हस्तिमाध्यमेन आगतोऽयं स्वरः। स्वरोत्पत्तिस्थानं सन्धयः सन्ति। स्वरस्यास्य प्रथमं गानं तुम्बुरु ऋषिणा अभवत्। अस्य स्वरस्य देवता आदित्यो विद्यते। उपर्युक्तेन सामवेदीय स्वरमाध्यमेन जीवानां विकासः भवति इति प्रतिभाति। सामवेदीय मंत्राणां गायनेन उच्चारणेन वा ध्वनितरंगः प्रसारितो भवति। तेन ध्वनितरंगेण अस्माकं पर्यावरणं शुद्धं भवति। पर्यावरणे शुद्धे सत्येव सम्यक् जीवनं भवितुं शक्यते। अशुद्धे पर्यावरणे शरीर रोगयुक्तो भवति। येन अल्प आयुवन्तः जनाः भवन्ति भविष्यन्ति वा। यागादीनाम् अनुष्ठाने सामवेदीय मंत्राणां प्रयोगेण देवाः शीघ्रं प्रसीदन्ति। तेन तस्यानुष्ठानेन जनाः फलान्वितो भवन्ति इत्यनेन प्रकारेण महद उपकारकम् अस्ति अयं सामवेदः। अग्रिमः प्रकल्पः विद्यते सामभाष्यकाराः। मंत्राणां सुगमतापूर्वकम् अर्थज्ञानाय भाष्यं क्रियन्ते। भाष्यं ये कुर्वन्ति आचार्याः ते भाष्यकाराः भवन्ति। सर्वे सर्वं न जानन्ति इति प्रसिद्धेन वाक्येन एवं प्रतीयते भाष्यकाराः भिन्नाः भिन्नाः भवन्ति। यः भाष्यकारः यस्य वेदस्य भाष्यं करोति तस्य भाष्यकारस्य नाम तेन सह संपृक्तो भवति। यथा ऋग्वेदस्य भाष्यं यः आचार्यः करोति तस्य नाम ऋग्वेद भाष्यकारो भवति। तेनैव प्रकारेण सामवेदस्य
भाष्यं ये कुर्वन्ति ते सामभाष्यकाराः भवन्ति। अत्रास्मिन् प्रकरणे सामवेदस्य भाष्यकाराणां विषये वयं ज्ञानार्जनं कुर्मः। अत्र भाष्यकारः विद्यते सायणाचार्यः। सायणाचार्यस्य पितुः नाम मायणः, मातुर्नाम श्रीमती, अग्रजस्य नाम माधवः एवं कनिष्ठ भ्रातुर्नाम भोगनाथ आसीत्। सायणः विजयनगरस्य महाराज्ञ बुक्कस्य महामात्य आसीत्। इमे आचार्याः चतुर्षु वेदेषु महत्वपूर्णं प्रामाणिकञ्च भाष्यं लिखितवन्तः। द्वितीयः भाष्यकारोऽस्ति माधवः। माधवः ग्रन्थानामनुसारेण सामवेदस्य प्रथमो भाष्यकारः माधवः प्रतीयते। अस्याचार्यस्य कालः षष्ठ्यां शताब्द्यां प्राप्यते। आचार्य माधवस्य पितुर्नाम नारायण आसीत्। एतेषां भाष्यं सामवेदस्य उभयोः आर्चिकयोः प्राप्यते। माधवस्य भाष्यस्य नाम विवरणम् इति प्राप्यते। छन्दार्चिकस्य भाष्यस्य नाम छन्दसिका विवरणम् इति ख्यातमस्ति। उत्तरार्चिकस्य भाष्यस्य नाम उत्तरार्चिक विवरणम् इति ख्यातम् अस्ति। इदानीं पर्यन्तम् इदं भाष्यम् अमुद्रितम् अस्ति। प्रसिद्धसामज्ञाः आचार्याः सत्यव्रतसामश्रमी महोदयाः वदन्ति सायणभाष्यस्य संस्करणे अपि अस्य भाष्यस्य अंशः प्राप्यते। तत्र टिप्पणीरूपेण अपि प्राप्यते। माधवस्य इदं भाष्यम् अतीव महत्वपूर्णमस्ति। अग्रिमः भाष्यकारः भरतस्वामी। भरतस्वामी महोदयानां सामसंहितोपरि भाष्यं प्राप्यते। भाष्यम् इदम् अपि अप्रकाशितम् अस्ति इति लिख्यते। आचार्याणां भरतस्वामी महोदयानां भाष्ये स्ववंशस्य परिचयः प्राप्यते। तदनुसारेण कश्यपगोत्रीयोऽयम् आचार्यः अस्य पितरौ नामनि यज्ञदादेवी नारायणश्चास्तः। अनेन आचार्येण सामवेदस्य सर्वेषां ऋचाम् उपरि व्याख्या कृतवन्तः सन्ति। स्वकीयस्य ग्रन्थस्यारम्भे स्ववंशपरिचयात्मको श्लोकः इत्थं प्राप्यते। नत्वा नारायणं तातं तत्प्रसादादवाप्तधिः साम्नां श्रीभरतस्वामी काश्यपो व्याकरोदऋचं होसलाधीश्वरे पृथिवीं रामनाथे प्रशासति व्याख्याकृतेयं क्षेमेण श्रीरंगे वसता मया। भरतस्वामी महोदयानां भाष्यम् अतीव संक्षिप्त रूपेण अस्ति। पूर्व भाष्यकारात् आचार्य माधवात् स्वकीये भाष्ये पर्याप्तं साहाय्यं नीतवन्तः आचार्याः भरतस्वामी महोदयाः। अग्रिमः भाष्यकारः गुणविष्णुः। गुणविष्णुमहोदयाः साममन्त्राणां भाष्यकाराः सन्ति। मिथिलायां वङ्गप्रदेशे चातीव प्रसिद्धाः सन्त्येते।
सामवेदीय मंत्राणां नित्य नैमित्तिक विधीनाम् उपयोगे अस्य महोदयस्य इदं भाष्यम् अतीव महत्वपूर्णम् अस्ति। अस्य महोदयस्य छान्दोग्य मंत्र भाष्यस्य एकं सुष्ठु संस्करणं कलकत्ता संस्कृत परिषद नाम्नः संस्थातः प्रकाशिता अस्ति। ग्रन्थस्यास्य प्रस्तावनायां सम्पादकेन गुणविष्णुमहोदयेन नैकेषां महदुपकारकाणां विषयाणां विवेचनं कृतमस्ति। छान्दोग्य मंत्र भाष्यं गुणविष्णुमहोदयानां कृतिः अस्ति। मंत्र ब्राह्मण भाष्यं पारस्कर गृह्य सूत्र भाष्यञ्च अपि अस्य आचार्यस्य कृति मन्यते। अग्रिमः प्रकल्पः विद्यते सामवेदस्य शाखाः। तत्रादौ ब्रह्म परंपरया प्राप्तं वेदं चतुर्धाभ्यस्य ऋक्यजुः सामथर्वाख्यान् चतुरो वेदान् पैलवैशम्पायन जैमिनी सुमन्तुभ्यः क्रमादुपदिदेशः इत्यनेन एवं ज्ञायते सामवेदस्य आद्य आचार्य रूपेण जैमिनी महोदयाः स्वीकृता सन्ति। आचार्य जैमिनिः स्वपुत्रं सुमन्तुं सामवेदस्य ज्ञानं प्रददात्। श्रीमद्भागवत महापुराणे सामगानां परम्पराद्वयस्य उल्लेखः मिलति। प्राच्यसामगा उदीच्यसामगाश्च। हिरण्यनाभस्य शिष्यः पौरववंशीयः राज्ञः सन्नतिमान् महोदयस्य पुत्रः कृत आसीत्, येन अस्याः संहितायाः स्वशिष्यैः 24 प्रकारेण प्रवर्तनं कृतम्। कृतमहोदयस्य शिष्याणां संज्ञा कार्ता इत्यनेन ख्यापिता सन्ति। 24 येन प्रोक्ता वै सामसंहिताः स्मृतास्ते सामगाः प्राच्याः कार्ता नाम्नेः सामगाः। येषु शिष्येषु पंचशिष्याणाम् उल्लेखः श्रीमद्भागवते प्राप्यते। येषां पंचशिष्याणां नामानि क्रमशः लौगाक्षी, मांगली, कुल्य, कुसीद, कुक्षी इत्यादयः सन्ति। प्रतिशिष्यं सामसंहितायाः 100 अध्यापनम् अकारयत्। सहस्रवर्त्मा सामवेदः इत्यनेन प्रतिभाति सामवेदस्य सहस्रः शाखाः आसन्। सम्प्रति सामवेदस्य 3 शाखाः प्राप्यन्ते, येषां नामानि सन्ति कौथुमी, राणायनीया, जैमिनीया च। अग्रिमः प्रकल्पः अस्ति कौथुम शाखा। कौथुमीया शाखा सामवेदस्यातीव प्रसिद्धा शाखा अस्ति। अस्याः शाखायाः विभाजनम् अध्यायरूपेण, खण्डरूपेण, मन्त्ररूपेण चास्ति। कौथुम शाखाया एव एका शाखा ताण्ड्यशाखा विद्यते। अस्याः विशालकायं ब्राह्मणं ताण्ड्यमहाब्राह्मणम् अस्ति। अस्यैव ब्राह्मणस्य परनाम पंचविंशब्राह्मणं प्रौढब्राह्मणं वा विद्यते। भगवत्पादश्रीशङ्कराचार्यैः वेदान्तभाष्ये ताण्ड्यशब्दस्य बहुवारम् उल्लेखः कृतः। अग्रिमा शाखा राणायणीय शाखा विद्यते। सामवेदस्य द्वितीया शाखा राणायणीया शाखा अस्ति।
कौथुमीया राणायनीया उच्चारयन्ति तत्र राणायणीया जनाः हाउ राई इत्यादयः उच्चारयन्ति। राणायणीया शाखा मध्ये एका सात्यमुग्री शाखा विद्यते। महाभाष्ये प्राप्यते सात्यमुग्रीजनाः एकारस्य ओकारस्य च स्थाने ह्रस्व उच्चारणं कुर्वन्ति। छन्दोगानां सात्यमुग्री राणायणीयाः ह्रस्वानि पठन्ति, ननु च भोश्छन्दोगानां सात्यमुग्री राणायणीया इत्यादयः। अर्धम ओंकारं च अधीयते, सुजाते ये अश्वसु नृते अधवर्जो वो अद्रिभिः सुतम् इति महाभाष्ये प्राप्यते। अग्रिमा शाखा जैमिनीया शाखा विद्यते। वैदिक वाङ्मयस्य इतिहासे लिखितमस्ति जैमिनीयाः शाखायाः समग्रांशाः ब्राह्मण श्रौत गृह्य सूत्र सहिताः प्राप्यन्ते। जैमिनी संहिता लाहौर नगरात् प्रकाशिता अभवन्। तवलकार शाखा जैमिनीय शाखाया अवान्तर शाखा अस्ति। जैमिनी महोदयस्य शिष्यः आसन् तवलकार महोदयाः। जैमिनीय सामगानस्य प्रथमं प्रकाशनं संस्कृत विश्वविद्यालय वाराणसीतः जातः। आग्नेयः ऐन्द्रः पौमानश्चेते त्रयो भागाः सन्ति। कौथुमी संहितातः जैमिनीय साम संहितायाः पाठे सर्वथा भेदो नास्ति। अग्रिमः प्रकल्पः विद्यते सामगानस्य पद्धतिः। सामगानं तु चतुर्धा प्राप्यन्ते। ग्रामगानम्, आरण्यकगानम्, ऊह्यगानं, रहस्यगानं च। सामवेदे पूर्वार्चिकस्य प्रथमतः पंचमाध्यायगत मंत्राणाम् उपरि वेयगानं भवति। आरण्यके पर्वणि प्राप्तानां मंत्राणाम् उपरि आरण्यकगानं भवति। ऊहगानम्, ऊह्यगानं च उत्तरार्चिके उल्लिखितानां मंत्राणाम् उपरि क्रियन्ते। सामवेदीय मंत्राणाम् उपरि एकं, द्वे, त्रीणि इत्यादि संख्याः विलिख्यन्ते। अत्र एकम् इत्यङ्कस्य उदात्तः स्वरो भवति, द्व्यङ्कस्य स्वरितः स्वरो भवति, त्रि इत्यङ्कस्य अनुदात्तः स्वरो भवति। ऋग्वेदीय ऋचाम् उपरि उदात्तस्य किमपि संकेतो न भवति। सामवेदे उदात्तस्य कृते एक इति संख्या प्रयुज्यते। ऋग्वेदस्य स्वरितवर्णस्योपरि ऋजुरेखा भवति। सामवेदे तस्य कृते द्वे इति संख्या प्रयुज्यते। अनेन प्रकारेण अनुदात्तस्य स्थाने वर्णस्य अधोभागे एका तिर्यकरेखा क्रियते। उदात्तानन्तरे अनुदात्तोपरि स्वरितस्य संकेतो भवति। स्वरितस्यानन्तरे अनुदात्तवर्णः संकेतशून्यो भवति। प्रकारेणानेन सामवेदे द्विसङ्ख्यानन्तरम् अनुदात्तवर्णः भवेत् चेत् तस्योपरि अङ्कस्य प्रयोगः न भविष्यति, रिक्तः तत्र भवति। एतादृशानां रिक्तवर्णानां संज्ञा प्रचयो भवति। अस्योच्चारणम् एकस्वरेण सह क्रियते। सामवेदः मुख्यरूपेण उपासनायाः वेदः अस्ति। अस्मिन् मुख्यतया अग्नि, इंद्र, सोम देवतानां च कृते संबन्धिताः मन्त्राः सन्ति।
सोमयाग संबंधी पवमान संबंधी च मंत्राणां संख्या अधिका सन्ति। सामवेदस्य पूर्वार्चिके अग्नि इंद्र पवमान सोमादि संबंधितानां मंत्राणां संकलनम् अस्ति। वर्ण विषय दृष्ट्या सामवेदे रुचियुक्ताः तथ्याः प्राप्यन्ते। सामगान प्रकारः। सामगानं चतुर्धा विभाज्यन्ते। प्रथमम् अस्ति ग्रामे गीयगानं, द्वितीयम् अस्ति आरण्यगानम्, अस्य अपरनाम विद्यते आरण्यकगानं, तृतीयं गानम् अस्ति ऊहगानम्, अस्य तात्पर्यम् अस्ति विचारपूर्वकं गानानां विन्यासः। चतुर्थं गानं रहस्यगानम् अस्ति, अस्य गानस्य सर्वत्र उच्चारणं न क्रियन्ते, सर्वसाधारणानां जनानां सन्निधौ अस्य गानस्य उच्चारणं निषिद्धम् अस्ति। स्तोमस्तथा विष्टुतिः। शस्त्रस्तोत्रयोर्मध्ये अन्तरं भवति। शस्त्रस्य लक्षणम् अस्ति अप्रगीत मंत्र साध्या स्तुतिः शस्त्रम्। गायनं विना मंत्रेण संपादिताः स्तुतिः भवति। गीत मंत्र साध्या स्तुतिः। स्तुतिः सामवेदे भवति, शस्त्रं ऋग्वेदे भवति। स्तुति शब्दस्य प्रकारान्तरेण नाम स्तोम अस्ति। स्तोमानां प्रयोगः विशदरूपेण ताण्डमहाब्राह्मणे प्राप्यते। तत्र विविधानां स्तोमानां वर्णनं दृश्यन्ते, यथा त्रिविध स्तोमः, पंचदश स्तोमः, सप्तदश स्तोमः, एकविंश स्तोमः इत्यनेन प्रकारेण स्तोमानां प्रयोगः यज्ञे क्रियन्ते। स्तोमानां प्रयोगः त्रिचाम् उपरि भवति। तृतीय पर्याये एव स्तोमस्य स्वरूपं निष्पन्नं भवति। अस्यां वृत्तिजन्य गान प्रकारस्य संज्ञा विष्टुतिरस्ति, विशेषस्तुतिः विष्टुति भवति। साम विभागः। ऋचाणां गायनस्य यो विधिः सामवेदे प्रतिपादितः अस्ति सः क्लिष्टो विद्यते। विधीनां सम्यक् ज्ञानाय अध्ययनस्य आवश्यकता अस्ति। सामान्यरूपेण सामगानस्य पञ्चविभागाः निर्धारिताः सन्ति। विशिष्टरूपेण सप्तविभागाः सन्ति। सप्तविभागानां विवरणं छान्दोग्योपनिषदि प्राप्यते। प्रस्तावोद्गीत प्रतिहारोपद्रव निधनानि सामान्यतया पंचविभागाः सन्ति। सप्तविभागे आदौ हिंकारस्य वर्णनम् अस्ति। एवं प्रस्ताव विभागानन्तरम् आदिरस्ति तृतीयो विभागः। एवं प्रकारेण सप्त पंच विभागयोर्मध्ये भेदः दृश्यते। अनेन प्रकारेण सामवेदे विविधाः विषयाः प्रतिपादिताः सन्ति। भवन्तः वक्तुं शक्यन्ते गान पद्धत्याः विकासः सामवेदेन एव अभवत्। सारेगमपधनि इत्येतेषां सर्वेषां सप्तस्वराणाम् आगमनं सामवेदेन एव अभवत्। नारदीय शिक्षायाम् एवं प्राप्यते। सामवेदः अतीव महत्वपूर्णं वेदः अस्ति। सामवेदस्य स्थानम् अतीव महत्वपूर्णम् अस्ति। सर्वेषां जनानां कृते सामवेदस्य ज्ञानं भवेत् इति अस्ति अस्माकम् अभिप्रायः। धन्यवादः। नमो नमः।